ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ पञ्चमोऽध्यायः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजम् सूर्यस्तत्त्वम् सामवेदस्वरूपम् महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम्। ॐ घण्टाशूलहलानिशङ्कमुसले चक्रम् धनुः सायकम् अस्ताब्जैर्दधतीम् घनान्तविलसच्छीथाम् शुतुल्यप्रभाम् गौरीदेहसमुद्भवान् त्रिजगतामाधारभूताम् महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। ॐ क्लीं ऋषिरुवाच। Starting from Gita ji, we start, followed by Sonali ji, Shamta ji, and finally Renuka. अथ पञ्चमोऽध्यायः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम्। ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घणान्तविलसच्चीतांशुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगदाम् आधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यादिनीम्। ॐ क्लीं ऋषिरुवाच। Only one, Sharanji. Yeah, one time. ॐ अथ पञ्चमोऽध्यायः। अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम्। ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतांशुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। ॐ क्लीं ऋषिरुवाच। अथ पञ्चमोऽध्यायः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता
अनुष्टुप् छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः ध्यानं शूलहलानि शङ्खमुशले चक्रं धनुषायकं हस्ताब्जैर्दधतीं घणान्तविलसत्सिहितां सुतुल्यप्रभां गौरीदेहसमुद्भवां श्रीजगदाम् आधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भाति दैत्यार्तिनीम् ॐ क्लीं ऋषिरुवाच ॐ अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकं हस्ताब्जैर्दधतीं घणातविलसत् चीतां श्रुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगताम् आधारभूतां महापूर्वामत्र सरस्वतीम् अनुभजे शुम्भादिदैत्यार्दिनीम् ॐ क्लीं ऋषिरुवाच Shloka number 81 28. स्तुतासुरै Yes, 78. चितिरूपेण या कृष्णं एतद्व्याप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः चितिरूपेण या कृष्णं एतद्व्याप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः चितिरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः चितिरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः चितिरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः चितिरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः चितिरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः चितिरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः चितिरूपेण या कृष्णन्मेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः चितिरूपेण या कृष्णमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरैः पूर्वमभीष्टसंशयात् तथा सुरेन्द्रेण दिनेषु सेविता स्तुतासुरैः पूर्वमभीष्टसंशयात् तथा सुरेन्द्रेण दिनेषु सेविता स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता स्तुतासुरैः पूर्वमभीष्टसंश्रयात्
तथा सुरेन्द्रेण दिनेषु सेविता स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता स्तुतासुरैः पूर्वम् अभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता स्तुतासुरैर्पूर्वमभीष्ट संश्रया तथा सुरेन्द्रेण दिनेषु सेविता न सुरैः पूर्वमभीष्ट स्तुता सुर सुरैः सुरैर् सुरैर् न सुरैः सुरैर is wrong. Tata suraiv purvam. It can't be repa. Upadmaniyam, right? Upadmaniyam. स्तुता सुरैः पूर्वमभीष्ट संश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यपि चापदः करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यपि चापदः करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु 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 चापदः करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यपि भिहन्तु चापदः करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः स्तुतासुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः स्तुतासुरैः one more time. स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः
स्तुतासुरैः पूर्वमभीष्टसंशयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु शाबदः स्तुतासुरैः पूर्वमभीष्टसंशयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु शाबदः स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः स्तुता देवी स्तुता श्रीलिंग देवी सुरैः देवैः सुराः देवाः पूर्वं स्तुता देवी स्तुता devas worshipped Devi before. There must be reason because Priyojam Anudishya Namandopi Pavarte. So what is why they worship Abhishta Samshaya? Because they want to gain something. Ishta Vastu Praptaye, Ishta Siddhaye. So in our Sankalpa always is there, no? After we say Parameshwar Krityartha, whatever Ishta, Ishta Kamartha Siddhaye. So Ishta Samshaya Purvam Suragi Sutta. Then Surendrena, Indrena, Devanam Indraha, Suranam Indraha, Indraha, Dineshu. Every day Sevita, Sadi. Sa Shubha Hetuhu. Shubhasya Hetuhu. She is the cause of all the Shubha auspiciousness. Ishwari. Sa Naha Karatu. Naha is Asmakam. Asmat Shabda. Asmakam Naha. Shashti Vasti Uru. Shubhani. Padrani. Karotu. Karotu should be connected. Shubhani, may she give all auspiciousness and abhigantu. Chapadaha. Chapada means cha, apadaha. Apad is adversity. Adversities, unfortunate situations, events. Abhigantu, may she remove. Abhigantu. Badrani, abhigantu. Badrani, abhigantu. Sandhi. So, to read properly. Shubhani, Badrani, abhigantu. Chapadaha. Just a shloka. या साम्प्रतं चोद्धतदैत्यतापितैः अस्माभिरीशा च सुहैर्नमस्यते. How I split? Second time in between I will not split. या साम्प्रतं चोद्धतदैत्यतापितैः अस्माभिरीशा च सुहैर्नमस्यते. या साम्प्रतं चोद्धतदैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या साम्प्रतं चोद्धतदैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या साम्प्रतं चोद्धतदैत्यतापितैः अस्माभिरीशा च सुरैर्नमस्यते या साम्प्रतं चोद्धतदैत्यतापितैः अस्माभिरीशा च सुरैर्नमस्यते या साम्प्रतं तदैत्य तापितैरस्माभिः Chodhata meaning Chodhata. You know Sanskritam, right? Uddhata. Udd plus Hata. Andhatu. Hata. Hata is attack, torture. Uddhata. Uddhata Daitya Tapitaihi.
या साम्प्रतं शोद्धत शोद्धतैर्दैत्यस्तापितैरस्माभिरीशा च ससुरैर्नमस्यते या साम्प्रतं शोद्धतैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या साम्प्रतं चोदत दैत्यतापितैः अस्माभिरीशा च सुरैर्नमस्यते या साम्प्रतं चोदत दैत्यतापितैः अस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः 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 या साम्प्रतं चोद्धतदैत्यतापितैरस्माभिरेषा च न सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः या साम्प्रतं तो चोदतदैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः या साम्प्रतं चोदतदैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः या साम्प्रतं चोद्धत दैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः या साम्प्रतं चोद्धत दैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः या साम्प्रतं चोद्धतैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः या साम्प्रतं चोद्धत अस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः या साम्प्रतं चोद्धतदैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते
या च स्मृता तत्क्षणमेव हन्ति न सर्वापदो भक्तिविनम्रमूर्तिभिः या साम्प्रतं चोदत दैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति न सर्वापदो भक्तिविनम्रमूर्तिभिः नमस्यते या नमस्यते, the one who is worshipped. Ya sampratam is aduna now. Cha uddata daitya tapitaihi suraihi. Daitya tapi uddata is hurt. Tapita is tormented. So hurt and therefore tormented by daityas is asuras. Uddata or could be uddata is ud plus ata, proud, arrogant. That meaning that is possible. So that is good. The daityas who are haughty, proud, and by them the suraha were tortured, and who asmadhihi, by us, by we are tortured, we devas were tortured, and you are worshipped by us. And you, when you are remembered, yas smrta, that she, when remembered, that moment itself, that kshanameva, naha sarva padaha, all our misfortunes, problems, calamities, anti, she destroys the problems of those people who bhakti vinamra murti bihi. Bhakti vinamra murti bihi yasmrta. Bhakti, devotion, and vinamra, humility. So in this form, the one who is remembered, that she will protect us by killing all our enemies. Takshanameva hanti, all the sarva padaha hanti, all the adversities she will destroy. Then ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती एवं स्तवादियुक्तानां देवानां तत्र पार्वती ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती एवं स्तवादियुक्तानां देवानां तत्र पार्वती ऋषिरुवाच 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 एवं सवादियुक्तानां देवानां तत्र पार्वती एवं सवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौ तो ये जाह्नव्या नृपनन्दन स्नातुमभ्याययौ तो ये जाह्नव्या नृपनन्दन गीता जी स्नातुम् अभ्याययौ ये जाह्नव्या निपन्दन स्नातुम् अभ्याययौ ये जाह्नव्या निपन्दन not Janavya, जाह्नव्या sorry Jahnavi, जाह्नव्या निपन्दन Nripananda, Janavya, Nripanandana. तानु Snato, स्नातु Snanam to take bath. स्नातुमभ्याययौ तो ये जाह्नव्या नृपनन्दन स्नातुमभ्याययौ तो ये जाह्नव्या नृपनन्दन
स्नातुम् अभ्याययौतो ये जाह्नव्या नृपनन्दन स्नातुम् अभ्याययौतो ये जाह्नव्या नृपनन्दन स्नातुमभ्याययोतो ये जानव्या नृपनन्दन स्नातुमभ्याययोतो ये जानव्या नृपनन्दन एवं स्तवादयुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययोतो ये जानव्या नृपनन्दन एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुम् अभ्याययौतो ये जाह्नव्या नृपनन्दन एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुम् अभ्याययौतो ये जाह्नव्या नृपनन्दन एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौतो ये जाह्नव्या नृपनन्दन एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौतो ये जाह्नव्या नृपनन्दन ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुम् अभ्याययौतो ये जाह्नव्या नृपनन्दन एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुम् अभ्याययौतो ये जाह्नव्या नृपनन्दन ऋषिरुवाच एवं सवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययोतो ये जानव्या नृपनन्दन एवं सवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययोतो ये जानव्या नृपनन्दन Rishiruvacha, ye Nripanandana. Nripanandana addressing to the Nripa, that is Suratha. That is Rishi is Metas Rishi. So, Evam, in this way, when Devas are engaged in praising the goddess, the Devi, Savadhyuktanam Devanam Asti, Tatra, there, Parvati, Snatum Abhyaya, Abhyaya means she came in Nripanandana, Nripanandana Sambodhana. Janavya, what vibhakti? Jantaji, what vibhakti? Janavya. Even, what is the Janavya, what vibhakti? Nadya. It looks like that, right? Then the meaning will not fit. Janavya, Adya, Tritiya. To ye, in the water. Water. vibhakti. No. Janavyaha, to ye, Sandhi. Visarga is gone. Janavya looks like Tritiya. It is not. Yeah, okay. In the waters of the Janavi Ganga. What is the meaning? Janavyaha, to ye, Snatum, to bathe. Abhyayayo, Abhya litlakara, Agatavati, Ka Parvati. Okay. That is why I asked, what is the meaning? What is the vibhakti? Janavyaha toye, that is use Sandhi Vicheda. Shashti vibhakti. Ekavachana. Okay, and Tritiya. That meaning will not fit there. Yeah, Shashti vibhakti. Sabravitan suran subhrur bhavadvistuyate traka. Sabravitan suran subhrur bhavadvistuyate traka. ताभ्रवीतान् सुरान् शुभ्रूर्भवद्भिस्तूयतेऽत्र का साब्रवीतान् सुरान् शुभ्रूर्भवद्भिस्तूयतेऽत्र का साब्रवीतान् सुरान् शुभ्रुर्भवद्भिस्तूयतेऽत्र का साब्रवीतान्
तान् सुरान् भवद्भिस्तूयतेऽत्र का सा ब्रवीत्तान् सुरान् शुभ्रुर्भवद्भिस्तूयतेऽत्र का सा ब्रवीत्तान् सुरान् शुभ्रुर्भवद्भिस्तूयतेऽत्र का स्तूयतेऽत्र स्तूयतेऽत्र का सा ब्रवीत्तान् सुरान् शुभ्रुर्भवद्भिस्तूयतेऽत्र का सा ब्रवीत्तान् सुरान् शुभ्रुर्भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्याः समुद्भूता ब्रवीच्छिवा शरीरकोशतश्चास्याः समुद्भूता ब्रवीच्छिवा शरीरकोशतश्चास्या समुद्भूता ब्रवीच्छिवा शरीरकोशतश्चास्या समुद्भूता ब्रवीच्छिवा शरीरकोशतश्चास्याः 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 समुद्भूता ब्रवीच्छिवा The difficult to read this. Lot of you do sandhi vicheda to understand the word. Then becomes easy. Sa brabhitan suran subhrurbhavadbhistuyate traka शरीरकोशतश्चास्य समुद्भूता ब्रवीच्छिवा. सा Want me to chant ब्रवीत् again? Yes, Yeah, please. Charanji. Listen carefully. Sa brabhitan suran subhrurbhavadbhistuyate traka शरीरकोशतश्चास्य समुद्भूता ब्रवीच्छिवा. ब्रवीच्छिवा. सा ब्रवीतान् सुरान् शुभ्रुर्भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्या समुद्भूता ब्रवीच्छिवा सा ब्रवीतान् सुरान् शुभ्रुर्भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्या समुद्भूता ब्रवीच्छिवा सा ब्रवीत्तान् सुरान् शुभ्रोर्भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्याः समुद्भूता ब्रवीच्छिवा सा ब्रवीत्तान् सुरान् शुभ्रोर्भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्याः समुद्भूता ब्रवीच्छिवा सा ब्रवीत्तान् सुरान् शुभ्रुर्भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्याः समुद्भूता ब्रवीच्छिवा सा ब्रवीत्तान् सुरान् शुभ्रुर्भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्याः समुद्भूता ब्रवीच्छिवा सा ब्रवीत्तान् सुरान् शुभ्रुर्भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्यात् समुद्भूता ब्रवीच्छिवा सा ब्रवीत्तान् सुरान् शुभ्रुर्भवद्भिस्तूयतेऽत्र का
शरीरकोशतश्चास्या समुद्भूता ब्रवीच्छिवा. It's simple actually. Sa abravit. Then Sa is that Parvati who came to bathe in the waters of the Ganga. Abravit Tan Suran. She said to those devas, Bhavadbhigi ka subruhu stuyate, whom you are praising here. Subruhu. Which one? Sushtu Bruhu. Which one? Whom you are praising here. Then the Sharira Koshataha. From her body itself, there came Asyaha Samudruta. From her body itself came Samudbhuta, another a goddess, which is Shiva. Shiva is Trilinga. She appeared. Samudbhuta Abravit. She emerged from her body and she told, they are praising me. That is meaning that aspect of Parvati, they are praising. Parvati is, and the goddess is not different. That is, Devas are praising her. स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः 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 स्तोत्रं ममैतत् क्रियते दैत्यनिराकृतैः स्तोत्रं ममैतत् क्रियते दैत्यनिराकृतैः स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः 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 स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः स्तोत्रं ममैतत् क्रियते स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः
स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः न स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः मम स्तोत्रम् एतत् स्तोत्रम् शुम्भ दैत्यादि निराकृतैः क्रियते. So these praise, they praise. Mama etat stotram kriyate, they praise me. Etat stotram, Mama, this belongs to me. They praise me. By whom? Shumba Daityadi Nirakratahi. By Shumba, who is an Asura. By Shumba, these devas who were thrown away, that is defeated. And Devagi Samastahi, by all the devas, Samare in the battlefield. Nishumbena Parajitahi, defeated by the Rishumba. Shumba and Nishumba, these two asuras, defeated the devas. Devas who were defeated by them, those devas, they praise me. Therefore, they praise me. Stotram, Mama Stotram. Etat Stotram, Mama. It's for me. Chaturtyarte Shashti Vibhakti, Mama. Then 87, Shloka number. Sharidakoshat Yattasya Parvatya Nisrutambica. Sharidakoshat Yattasya Parvatya Nisrutambica. शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका शरीरकोशाद्यत्तस्या पार्वत्यस्याः पार्वत्या निःसृताम्बिका शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका शरीरकोशाद् यत्तस्याः पार्वत्या निःसृताम्बिका शरीरकोशाद् यत्तस्याः पार्वत्या निःसृताम्बिका शरीरकोशाद्यत्तस्या पार्वत्या निःसृताम्बिका शरीरकोशाद्यत्तस्या पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते. कौशिकीति समस्तेषु ततो लोकेषु गीयते. कौशिकीति समस्तेषु ततो लोकेषु गीयते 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 शरीरकोशात् यत्तस्याः पार्वत्या निःसृताम्बिका. कौशिकीति समस्तेषु ततो लोकेषु गीयते. शरीरकोशादत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते
शरीरकोशादत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। शरीरकोशाद् यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। शरीरकोशाद् यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। शरीरकोशाद्यत्तस्या पार्वत्यानुसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। शरीरकोशाद्यत्तस्या पार्वत्यानुसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्याः पार्वत्याः शरीरकोशात् निःसृताम्बिका. Ambika who emerged from the body of her Parvati. She is known in the world Lokeshu Kaushiki. She is called by the name Kaushiki. Simple shloka. Nothing to explain further. She is called Kaushiki. तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती. तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती. तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती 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 तस्यां विनिर्गतायां तु कृष्णा भूतापि पार्वती तस्यां विनिर्गतायां तु कृष्णा भूतापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया. कालिकेति समाख्याता हिमाचलकृताश्रया. कालिकेति समाख्याता हिमाचलकृताश्रया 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 तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती. कालिकेति समाख्याता हिमाचलकृताश्रया. तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती. कालिकेति समाख्याता हिमाचलकृताश्रया. तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती
कालिकेति समाख्याता हिमाचलकृताश्रया तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया तस्यां तस्याः पार्वत्याः शरीरात् कोशात् अंबिका who emerged, Nisrita Ambika, saw Tasyam Nirgatayam when she came out from the body of Parvati, that is, she manifested from her body. Then Parvati became black. It means she has transferred all the beauty, everything to that avatara. And therefore she became black and she went to Himachala. Kaliketi Samakhyata, which is Himachala Kratashaya. Kalika iti Samakhyata. Therefore she is known by the name Kalika because she has become black, having given all the power, beauty to that Devi who emerged from her body. Then she Himachala Kratashaya, she who abides in the Himalaya, Parvati, because Himavan Putri. Tatombikam param rupam bibhradam sumanoharam. Tatombikam param rupam bibhradam sumanoharam. ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरम् ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरम् ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरम् ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरम् ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरम् ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरम् ददर्श दण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ददर्श चण्डो मुण्डश्च भृत्यौ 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 शुम्भनिशुम्भयोः ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरम् ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं
ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भ निशुम्भयोः ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः Ambikam param rupam sumanoharam rupam. Dadarsha, this two people saw Chanda and Munda. These are they are the Bhrityo servants of Shumba and Nishumba. The Shumba and Nishumba Asuras attendant servants of this Chanda and Munda. So she saw this Devi who was beautiful. Someone Dibra now who having this beautiful form. Then the sloka 90 to 90th that we will stop. ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा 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 ताभ्यां शुम्भाय साख्याता अतीव सुमनोहरा ताभ्यां शुम्भाय साख्याता अतीव सुमनोहरा ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्तीमाचलम् काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम् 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 काप्यास्ते श्रीमहाराज भासयन्ती हिमाचलम् काप्यास्ते श्रीमहाराज भासयन्ती हिमाचलम् ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम् ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम्
ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम् ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम् ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम् ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम् ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम् ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम् ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम् So Tabhyam by these two, Chantamunda Abhyam, Shumba, Rasura was told, what there lives a woman, Stri, Manohara, Sumanohara, a beautiful one, Aste, Kapi, some woman, beautiful woman, a Maharaja, she lives in the Himalayas. In fact, Himalaya is Vasayanti, shines due to her. She is adding beauty to the Himalayas. See, they report to the Shumba. The 91, this is a bigger chapter. You'll see. So 91, the next class. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Yadaksharapadabhrashtam Matrahinanta Yadbhavet Tatsarvam Kshamyata Devi Sida Parameshwari Om Tatsat Sarvam Brahma Pranamastu Dhanyavadah धन्यवादः धन्यवादः जी। हरि ओम जी।